कामाख्या देवी कवच. नारद उवाच. कवचं कीदृशं देव्या महाभयनिवर्तकम् कामाख्यायास्तु तद्ब्रूहि साम्प्रतं मे महेश्वर. श्री महादेव उवाच. शृणुष्व परमं गुह्यं महाभयनिवर्तकम् कामाख्याया सुरश्रेष्ठ कवचं सर्वमङ्गलम् यस्य स्मरणमात्रेण योगिनी डाकिनी गणा राक्षसो विघ्नकारिण्य याश्चात्मविघ्नकारिकः श्रुतपिपासा तथा निद्रा तथान्ये ये च विघ्नदा दुरादपि पलायन्ते कवचस्य प्रसादता निर्भयो जायते मर्त्य तेजस्वी भैरवोऽपम् समासक्तमनासक्त मनाश्चापि जपहोमादिकर्मसु भवेच्च मन्त्रतन्त्राणां निर्विघ्नेन सुसिद्धये. अथ कवचम्. ॐ प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी अग्नेयां षोडशी पातु याम्या धूमावती स्वयं नैऋत्या भैरवी पातु वारुण्या भुवनेश्वरी वायव्यां सततं पातु छिन्नमस्ता महेश्वरी कौबेर्या पातु मे नित्यं श्रीविद्या बगलामुखी ऐशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी ऊर्ध्वं रक्षतु मे विद्या मातङ्गी पीठवासिनी सर्वता पातु मे नित्यं कामाख्या कालिका स्वयं ब्रह्मरूपा महाविद्या सर्वविद्यामयी स्वयं शीर्षे रक्षतु मे दुर्गा भालं श्रीभवमोहिनी त्रिपुरा भृगुये पातु शर्वाणि पातु नासिकां चक्षुषी चण्डिका पातु श्रोत्रे नीलसरस्वती मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती जिह्वा रक्षतु मे देवी जिह्वा ललनभीषणा वागदेवी वदनं पातु वक्षः पातु महेश्वरी बाहुमहाभुजा पातु कराङ्गुलिसुरेश्वरी पृष्ठता पातु भीमास्या कट्यां देवी दिगम्बरी उदरं पातु मे नित्यं महाविद्या महोदरी उग्रतारा महादेवी जङ्घोरूपरि रक्षतु गुदं मुष्कं च मेण्ढं च नाभिं च सूरसुन्दरी पदाङ्गुली सदा पातु भवानी त्रिशदेश्वरी रक्तमासास्थिमज्जादीन् पातु देवी शवासना महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी भस्माञ्चलगता दिव्य सिंहासनकृताश्रया पातु श्रीकालिका देवी सर्वोत्पातेषु सर्वदा रक्षाहीन तु यतस्थानं कवचेनापि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणी. फलश्रुती.
इदं तु परमं गुह्यं कवचं मुनिसत्तदं कामाख्याया मयोक्तं ते सर्वरक्षाकरं परम् अनेन कृत्वा रक्षान्तु निर्भया साधको भवेत् न तं स्पृदे वयं घोरं मन्त्रं सिद्धिविरोधकं जायते च मनःसिद्धि निर्विघ्नं महामते इदं यो धारयेत् कण्ठे बाही वा कवचं महत् अव्याहताज्ञ स भवेत् सर्वविद्याविशारदा सर्वत्र लभते सौख्यं मङ्गलं तु दिने दिने यत्पठेत् प्रयतो भूत्वा कवचं चेदमद्भुतं सद्देव्या पदवी याति सत्यं सत्यं न संशयः इति कामाख्या देवी कवचं सम्पूर्णं श्रीकृष्णार्पणमस्तु। श्री स्वामी समर्थ।